सूत्रधारः आर्य संपन्नं भोजनं निस्सपत्नं च अपि च दक्षिणा कापि ते भविष्यति पुनर्निपत्थे भो यदानीं प्रथममेव प्रत्यादिष्टोऽसि तत्कैदानीं ते निर्बन्धः पदे पदे माम् अनुबन्धुम् सूत्रधार प्रत्यादिष्टोऽस्मि एतेन भवतु अन्यं ब्राह्मणम् उपनिमन्त्रयामि इति निष्क्रान्तः। सूत्रधारः तस्मात् पूर्वं पुनः नेपथ्ये वचनं श्रूयते कस्य मैत्रेयस्य भो यदिदानीं प्रथममेव प्रत्यादिष्टोऽसि मया उक्तमस्ति तत् कः इदानीं ते निर्बन्धः किमर्थं मां पुनः पुनः निमन्त्रयसि कमपि अन्यम् आमन्त्रयति इति सूत्रधारः प्रत्यादिष्टोऽस्मि एतेन अस्तु भवतु अन्यं ब्राह्मणम् निमन्त्रयामि। अयं सूत्रधारः अन्यब्राह्मणस्य अन्वेषणार्थं गच्छति। भवत्या सूत्रधारः किमर्थम् अन्यं ब्राह्मणं द्रष्टुमिच्छति केन कारणेन किमर्थम् आमन्त्रयितुमिच्छति मैत्रेयः व्यस्तः अस्ति तदर्थम् इदानीं केन कार्यं वृतं केन कार्यमिति केन कार्यमिति पृष्टं तेन पूर्वं व्रतस्य पूरणं कथं भवति ब्राह्मणः आवश्यकः ब्राह्मणः किमर्थम् आवश्यकः भोजनार्थं सूत्रधारस्यापि बहु बुभुक्षा अस्ति तर्हि आदौ ब्राह्मणस्य भोजनं भवेत् तस्मात् अनन्तरमेव सूत्रधारस्यापि भोजनं भवितुमर्हति अन्यथा तस्य बुभुक्षा निवारणं न भवति इति सः निष्क्रान्तः। इदानीं किं भवति अग्रे पश्यामः। इति आमुखम् इति इदानीम् आमुखम् इत्युक्ते समाप्तम्। आमुख्यं किं भवति आमुखं समाप्तम्। एतावत्पर्यन्तम् आमुखम् आसीत्। आमुखम् इत्युक्ते पीठिका प्रस्तावना भूमिका इति introduction. So this is like an entry into the main subject. आमुखम् इत्युक्ते मुखम् इत्युक्ते प्रवेशः समाप्तम्। अग्रे प्रविश्य प्रावारहस्तः प्रावारहस्तः प्रविश्य कः प्रविशति अग्रे अस्ति अत्र कः प्रविशति मैत्रेयः मैत्रेयस्य वचनमस्ति इति कृत्वा अत्र स्पष्टं भवति प्रविश्य प्रावारहस्तः मैत्रेयः वदति। प्रावारहस्तः कः हस्त इत्युक्ते जानीमः प्रावारः व्हाट इज प्रावार यथा आवारः तत्र आवरणमिति चिन्तयतु। आवारः इत्युक्ते आवरणं यत् वस्त्रं
आवरणार्थं प्रयोगः तस्य भवति प्रावारः इति इत्युक्ते आच्छादनं कम्बलः इति चिन्तयतु कम्बलः हस्तः so he is holding like a kambala what is kambala in English shawl like a shawl like a shawl yeah so holding it he enters Maitreya एतावत् पर्यन्तं मैत्रेयः कुत्र आसीत् नेपथ्ये आसीत् इदानीं पुरतः आगच्छति प्रवेशः भवति रङ्गमञ्चे तस्य मैत्रेयः वदति किं वदति कोऽपि पठितुमिच्छति अत्र अहं पठामि महोदय मैत्रेयः अन्नब्रह्मणम् इति पूर्वोक्तं पठित्वा अन्नब्रह्मणम् इत्युक्ते किं महोदय तदा प्राकृते किमपि आसीत् पूर्वं किम् आसीत् ओके पूर्वं किम् एकं पश्यामः मैत्रेयस्य वचनं किम् आसीत् पूर्वं प्राय एतदेव भो अन्यं ब्राह्मणम् अन्नब्राह्मणम् अन्यं ब्राह्मणम् ओके ओके सम्यक् सम्यक् पुनः वदति सा प्रविश्य पुनः तदेव वाक्यं वदति अन्यं ब्राह्मणं तस्य अन्वेषणं करोतु इति पुनः वदति पुनः उक्त्वा अग्रे अथवा मयापि मैत्रेयेण परस्य आमन्त्रणकानि प्रेक्षितव्यानि अथवा मयापि मैत्रेयेण परस्य आमन्त्रणकानि प्रेक्षितव्यानि सो सः चिन्तयति मया एव अन्यं ब्राह्मणं अन्यस्य ब्राह्मणस्य परिशीलनं कर्तुम् आवश्यकः पुनः पूर्वं किम् उक्तमासीत् तेन सूत्रधारः वदति मयापि अन्यं ब्राह्मणं निमन्त्रणं दातुम् अर्हति इति सूत्रधारः इदानीं निष्क्रान्तः पूर्वं सूत्रधारस्य निष्क्रमणात् पूर्वं मैत्रेयस्य वचनं किम् आसीत् अहं नागन्तुं न शक्नोमि भवान् अपि अन्यं ब्राह्मणं आह्वयतु अथवा निमन्त्रणं ददातु अस्तु अहं कस्मिंश्चित् कार्ये मग्नोऽस्मि इदानीम् अन्यं ब्राह्मणं तम् अन्विष्यतु इति पुनः मैत्रेयः इदानीं चिन्तयति ओके अन्यं ब्राह्मणं पृच्छति ओ नो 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 पुनः मया चिन्तनीयं पुनश्चिन्तनीयं किम् ओके अथवा मया अपि मया कः अत्र मया इत्युक्ते केन मैत्रेयेण मैत्रेयेण मया अपि मया इत्युक्ते मैत्रेयेण एव मैत्रेयेण अपि परस्य आमन्त्रणकानि प्रेक्षितव्यानि सो आमन्त्रणक इत्युक्ते आमन्त्रणमेव निमन्त्रणम् आमन्त्रणमेव आम् मया एव द्रष्टुम् आवश्यकं खलु न मया एव न मया अपि ओके सो ओके मया अपि अन्यं ब्राह्मणं परिशीलनम् अन्यं नास्ति अत्र अन्यं किमपि नास्ति मया अपि परस्य आमन्त्रणकानि प्रेक्षितव्यानि ब्राह्मणं न परस्य आमन्त्रणं प्रेक्षितव्यानि इत्युक्ते द्रष्टव्यानि चिन्तितव्यं
चिन्तनीयम् इति। परस्य इत्युक्ते किम्? अन्यस्य कस्यचित् जनस्य आमन्त्रणं अन्य स्थाने अन्य अपि स्थाने यदि आमन्त्रणमस्ति तर्हि तत्र तस्य चिन्तनमपि कर्तुम् अर्हति। ओके, करणीयम्। किमर्थम्? इदानीं मैत्रेयः कः अस्ति? हू इस् मैत्रेयः? मैत्रेय ब्राह्मणः। कुत्रापि भोजनस्य निमन्त्रणमस्ति, तत्र सः परन्तु मैत्रेयः कस्य मित्रमस्ति? कस्य मित्रं? चारुदत्तस्य मित्रं। चारुदत्तस्य मित्रमस्ति। चारुदत्तस्य सखा अस्ति। चारुदत्तस्य गृहे एव वसति। तो तस्मिन् गृहे एव चारुदत्तस्य समीपे एव भूरिभोजनं करोति स्म पूर्वम्। इदानीं चारुदत्तः दरिद्रः। तत्र चारुदत्तस्य समीपे तावत् धनं नास्ति, समृद्धिः नास्ति, दरिद्रः अस्ति, तावत् भोजनं तत्र न प्राप्यते तत्र इदानीं। तर्हि कः मैत्रेयेण इदानीं मैत्रेयः अपि चिन्तयति, परस्य इत्युक्ते चारुदत्तं विना अन्यस्य परस्य आमन्त्रणमपि द्रष्टव्यं, चिन्तितव्यम्। ओके, अन्यः कोऽपि भोजनार्थम् इदानीम् आह्वयति, तत्रापि गन्तुं चिन्तनीयमिति। ओके ओके, हा इदानीं हा अवस्थे तूलयसि। सो या स्थिति या स्थित्या तुलनं करणीयम्। अत्र किञ्चित् कश्चित् विशेषः मैत्रेयेण परस्य आमन्त्रणकानि प्रेक्षितव्यानि इति अस्ति। आमन्त्रणकम् इति पदमस्ति। तत्र आमन्त्रणम् अपि पदं भवितुमर्हति। आमन्त्रणम् इत्युक्ते किम्? आह्वानं। तत्र क इति प्रत्ययः अस्ति। आमन्त्रणक, यथा बाल बालक, वृक्ष वृक्षक इति भवति, तथा आमन्त्रणक इति अस्ति। ककारः अत्र बहुधा बाहुल्यात् युज्यते। ककार क प्रत्यय, it is used in different contexts, but here we can think that amantrana, for example, vruksha vrukshaka. So there kakara is used mostly in the kutsitartha. Kutsitartha ityukte nicharthe, like at a lower level. So ruksha is there. Rukshaka means it is a small plant or not a small tree. Rukshaka, or sometimes that is like a small, like bala balaka, but in some cases it also kutsita means not a great plant, not a great tree, not a good tree, like it's a thorny tree or like a not useful, useless tree kind of thing. Rukshaka, like that. Here also amantranaka can be assumed that amantrana is generally ahvana bhavati, parantu amantranaka means it is not having a good sense about it. I don't like that amantrana, so but I still want to consider it. So it's like amantranaka. Okay. Not in a good reference. Amantranaka. Parasya amantranakani prekshitavyani. Okay. Chintitavyaani. Okay.
तदर्थं तुलनं करणीयम् इति चिन्तयति। अवस्थे तुलयसि, अवस्थे अत्र किम् अस्ति अस्य अर्थः? स्थित्याम्। प्रातिपदिकं किम्? अवस्था। नो, अवस्था। अवस्था एव, अवस्था सम्बोधनम्। आकार लता उमा अस्ति तत्र। ओके, सो अवस्था एव। ओके, प्रथमम् एतद् अहं चिन्तनं कृत्। ओके, सो अवस्थे तुलयसि। अवस्थे इत्युक्ते मम स्थितिः, मै फेट्। अवस्थे दुस्थितिः। सो इति अवस्थे तुलयसि। प्रथमविभक्ति द्विवचनं खलु? मध्यमपुरुष एकवचनं तुलयसि। वचनं अवस्थे इति सम्बोधनम्। सम्बोधनमस्ति अवस्थे। ओके, सम्बोधनम्। ओके, अवस्थे तुलयसि। इति अस्ति, हे नास्ति। इत्युक्ते something like sambodhanam. Sambodhanam, but it is like not bho or ho here. Because it is a custom. It is like hadik, like. Okay. It is not liking it. It's in a sad mood. Avasthe, oh fate, tulayasi. Tvam tulayasi iti artha. अवस्थां प्रति वचनं त्वं तुलयसि. What is तुलयसि? मध्यमपुरुष एकवचनं। अर्थः तुलनं करोषि। What is तुलनम् इत्युक्ते? बैलेन्सिङ्ग्, प्रोस् एण्ड् कोन्स्। अधिकं सम्यक् अस्ति तत्र एव गच्छामि इति। Is it compare? Compare? Tulayasi? You are comparing? Comparing, That is one. What else it could be? Anybody want to just comment? Tulayasi. So, tulayasi, what is the dhatu here? tul. तुल यथा चुर धातु अस्ति, राइट? चुर धातु गणः कः? चुरादिगणः। तो अट्लकारे कथं भवति रूपं? चोरयति, तोलयति इति भवति। तुला अस्ति चेत् तोलयति भवति। अत्र तोलयति नास्ति, तोलयसि नास्ति, तुलयसि अस्ति। To weigh, to measure. That is तोलनम् इत्युक्ते तोलयति इति इदं, परन्तु अत्र तुलयसि इति अस्ति, तोलयसि नास्ति. So he is not exactly saying you are weighing. He is saying tulayasi. So tulayasi ityukte in a different sense you have to take. Similar, but not exactly weighing. Tulayasi means you are like, what do you say? So this is like a nama dhatu. Tula asti chet, tula. Tula eva. Tula. So from there you can consider it as a nama dhatu, like putriyati tatha. Tulayasi ityukte you are उपरि अधः गच्छति इति वा? इत्युक्ते तस्य अवस्था एतादृशी अस्ति, उपरि स्थितवान् आसीत्, इदानीं बहु अधोभागे आसितवान् अस्ति. It means you are putting me in a quandary, like I can't decide. I mean, not decide.
so you are like testing me kind of, putting me like tulayasi, so you are putting me, what you call it, the catch 22 tulayasi. Agre. तुलयसि इति न प्राप्तं महोदय, तत्र तुलया इति अपि नास्ति, तुलया न भवति तत्र तुलयसि इति किम् उक्तवान् इत्युक्ते तत्र मध्यमपुरुषे एकवचने, किन्तु कीदृशः प्रयोगः? नामधातु इति चिन्तनीयं, यथा पुत्र इत्युक्ते पुत्रयति यथा भवति, पुत्र्यति, औत्सर्गिकधातु नास्ति. ओके, अतः देर् इस् वन् अनदर् पाठान्तर अस्ति, तूलयसि इत्यक्ति. इदानीं तुलयसि अत्र पाठः अस्ति, पाठान्तर अपि दत्तः अस्ति कुत्रचित्, तूलयसि इति, तु दीर्घतूल. तूल इत्युक्ते किम्? तूल इत्युक्ते तत्र निष्कर्ष इति भवति. निष्कर्षण, तूलसङ्घः, एक्स्ट्राक्ट् इति, तूल् इति धातुः, तूलः यथा तूलः वा तूल, धातुः तूल इति अस्ति, वादिगणीयधातुः. न धातु न, तत्र नामपदं पश्यतु, नामपदमेव अस्तु. There is tula in the dictionary. तूल, Oh, it's a hara. तूलसङ्घ. Tula is a cotton. Cotton. तूलयते, तत्र चुरादि आत्मनेपदी सकर्मकसेट् इति तूल इति तूलयते इति भवति, दीर्घी इति दत्तं. तूल इत्युक्ते काटन्. इदानीं तूलयसि इति पाठान्तरं भवति चेत्, तूलयसि मीन्स् यु आर् लाघवेन मां गणयसि इति. लाघव इत्युक्ते यु आर् ट्रीटिङ्ग् मी वेरि लैट्लि नौ. अवस्थे स्थितिः हे फेट्, सो यु आर् नाट् तुच्छः, स्थूलरूपेण इति एकः पाठान्तरः अस्ति. So you are now tuccharitya means I am now I have to go to other people's house for bhojana. So hey fate, now you are treating me like lightly, no? Or tuccha. Okay. Agre. यो नामाहं तत्र भवच्चारु दत्तस्य रुद्ध्या अहोरात्रं प्रयत्नसिद्धैरुद्गारसूरभिगद्दिर्मोदकैरेवाशितोऽभ्यन्तर रचतुः शालकद्वार उपविष्टो मल्लकशतपरिवृत्तचित्रकर इवाङ्गुलिभिः स्पृष्ट्वापनयामि नगरचत्वरवृषभ इव रोमन्थायमान तिष्ठामि स इदानीमहं तस्य दरिद्रतया यत्र तत्र चरित्वा गृहपारावत् इवावासनिमित्तमत्र गच्छामि. पुनः पठामि. यो नाम अहं तत्र भवतः चारुदत्तस्य रुद्या अहोरात्रं प्रयत्नसिद्धैरुः उद्गार सुरभिः गन्धि भीमोः सुरभिगन्धिभिः
मोदकैः एव आशित अभ्यन्तरचतुः शालकद्वार उपविष्टः चित्रकर मल्लकशतपरिवृत्तश्चित्रकर इवाङ्गुलिभिः स्पृष्ट्वा आपनयामि नगरचत्वरवृषभः इव रोमन्थायमानः तिष्ठामि। स इदानीम् अहं तस्य दरिद्रतया यत्र तत्र चरित्वा गृहपारवत् इव आवासनिमित्तम् अत्र आगच्छामि। अस्तु, इदानीम् एकैकं पदं पदार्थं पश्यामः। प्रथमं पदं किमस्ति? यः इति जानीमः, नाम इति जानीमः, अहं जानीमः। तत्र भवतः इति जानीमः। तत्र भवतः किं भवति? तत्र भवतः चारुदत्तस्य भवतः षष्ठी विभक्ति एकवचनं भवतः चारुदत्तस्य। न, तत्र भवतः इति अस्ति। तत्र भवतः अन्य कोऽपि तत्र किमपि भवति न, भवतः इत्युक्ते तत्र भवतः। ओके, अस्ति। तत्र भवतः इत्युक्ते सो हियर् तत्र पञ्चमी भवति, तः इति प्रत्ययः। चारुदत्तस्य इति अस्ति तत्र विशेषणं। तत्र भवतः चारुदत्तस्य। तत्र भवान् वदामि। तत्र भवान् इति पदं यथा भवान् इति अस्ति तथैव तत्र भवान् इति एकं पदं एकं पदमस्ति। तत्र षष्टि। इदानीं तत्र भवान् अत्र तत्र भवत्, तत्र भवान् इति तत्र भवति। तत्र भवान् इति कुत्र उपयुज्यते? सामान्यतः नाटकेषु इदं पदं दृश्यते, यथा तत्र भवान् इति बहु आदरार्थे। तत्र भवान्, अत्र भवान्, तत्र भवान्, तत्र भवतः, तत्र भवान् इत्युक्ते बहु आदरः अस्ति, करणीयमस्ति चेत् तत्र भवान् इति। It is like saying Bhavan only, but this is for with more respect. So यो नाम अहं तत्र भवतः चारुदत्तस्य इत्युक्ते तत्र भवति इत्युक्ते तस्य चारुदत्तस्य रुद्ध्या। What is रुद्ध्या? रुद्धिः अस्य पदस्य षष्ठी अथवा पञ्चमी। रुद्धिः अस्य अर्थः विनायकस्य पत्नी का? सिद्धिरुद्धि। सिद्धिरुद्धि। वृद्धिः इत्युक्ते उन्नतिः, समृद्धिः। रुद्ध्या इत्युक्ते समृद्ध्या अहोरात्रं पदं we know that. अहोरात्रम् इत्युक्ते अहर्निशं सर्वदा, दिवारात्रं सर्वदा। प्रयत्नसिद्धैः इत्युक्ते यदि प्रयत्नं करोति तर्हि सिद्धि प्राप्नोति इति। प्रयत्नात् अथवा प्रयत्नेन सिद्धिः भवति। तैः उद्गारसुरभिगन्धिभिः इति एकं पदम्। अस्मिन्
कानि पदानि सन्ति उद्गार इति एकं पदम् उद्गार वाट् इस् उद्गार उद्गार उच्चैः किमपि वदति इति उच्चैः शब्दः भवति उद्गारः सुरभि वाट् इस् सुरभि सुरभि इति सुगन्धः सम्यक् उद्गार सूरया कोऽपि वदति सुरभि इत्युक्ते परिमळ किं परिमळ सुवासः सुगन्ध इति एकं पुष्पं सुरभि गन्धिभिः सुरभिगन्धिभिः गन्धि इत्युक्ते किं गन्धः कः गन्धः यस्मिन् अस्ति इति भवति गन्धि करेक्ट् गन्धः यस्मिन् अस्ति गन्धस्य शीला स गन्धी सुरभिगन्धि इत्युक्ते सुगन्ध केवलं गन्ध इत्युक्ते केवलं वास एव अतः ग्राह्यते सुरभिगन्धिभिः इत्युक्ते यस्य गन्धः सुगन्धः अस्ति अनन्तरं मोदकैः वाट् इस् मोदकैः मोदक इस् लड्डुकं मोदकैः मोदनं भवति खादनेन तस्य खादनेन बहु मोदनं भवति इति मोदक मोदनं करोति बहु मोदः मोदकैः एव अशितः इति पदम् अशितः शीतं न अशितः खादनीयं भोजनपदार्थ खादितुम् अथवा भोजनं खादितः अथवा भुक्तः अशितः eaten the one who is eaten अभ्यन्तरचतुष्शालकद्वारे अभ्यन्तरचतुष्शालकद्वार इति अस्ति अतः द्वारे इति सन्धिः अभ्यन्तर इत्युक्ते किम् in between अभ्यन्तर इत्युक्ते in between चतुष्शालकद्वारे शाला अथवा शालक चतुष्शालकद्वारे चतुष्शालक किं भवति शालक इस् हाल् शाला हाल् चतुष्शालकद्वारे चतुष्शालकाः यत्र भवन्ति तत् चतुष्शालकं तस्य द्वारे इत्युक्ते तस्य प्रवेशप्रदेशे so what is chatushalaka here maybe in the old houses you can find them now also if you visit old houses or very old houses 1980s 50s so those chatusha in between there is a when you enter the house there is like a square in the middle a square area or rectangular area where like different halls they come and meet there central area so chatushalaka so in that place in that area chatushalaka dware upavishtah we know sitting mallaka shata parivritah mallaka shata parivritah what is mallaka shata Mallaka is wrestler. Mallah wrestler now here it is a different meaning mallaka
Mallaka Shata. So Mallaka is like a drinking patra, or just a container. It says here, Or lamp. Mallaka means lamp. Lamp no. stand. Or tooth. So many meanings. Yeah, many meanings. Vessel. Yeah. Here we have to take the context here. What is the next context here? Mallaka Shata. Shata means 100. Shata. Parivrata. Parivrata means surrounded. Chitrakaraha iva. Parivritah chitratrakara. Chitrakara. Chitrakara. Chitram karoti iti. Chitram karoti. Chitram means one painter. So painter Mallaka. Now you have to, in that context, Chitrakara painter Mallaka Shata Parivratah Chitrakara asti. Is Chitrakara painter is surrounded by Mallaka Shata. Means hundreds of Mallaka means you have to assume that here they are vessels or probably what you call those paint containers, small. They keep their paints in a small around that to paint when they are painting different paints, different colors. So Chitrakara iva Angulibhihi. What is Angulibhihi? Anguli. Tritiya Bahuvachanam. Angulibhi. Tritiya Bahuvachanam. So what is Anguli? Angulibhi. Using fingers. Spruštva. Punah. Spruštva. Punah. Apanayami. Apanayami. Take away. Apanayami is Uttam Purusha. उत्तम पुरुष अहम् अपनयामि इति मैत्रेयस्य उक्तिः मैत्रेयः वदति अहम् अपनयामि किम् अपनयामि पश्यामः स्पृष्ट्वा पृष्ट्वा अपनयामि इत्युक्ते आहरामि इति सो नयामि अपनयामि स्वीकरोमि अथवा दूरीकरोमि नगरचत्वर वृषभ इव नगर इति जानीमः वृषभ जानीमः वाट् इस् चत्वर mostly I studied in some books chatvara. I think you have forgotten. These are in the level 1 level 2 books. Chatvara you will see. Chatvara is 4. Chatvara is there, but Chatvara also I have seen. Chatvara is a spot of ground prepared for a sacrifice or a crossway. Cross, like a Nagare Chatvara bhavati chowk. Quadrangular place. Like bhavati Gandhi chowk, Nehru chowk. नगरचत्वर वृषभ इव नगरचत्वरेषु अथवा चत्वरे सामान्यतः पशवः तत्र तिष्ठन्ति कदाचित् बहुधा इत्युक्ते in the crossroads mostly at least in the villages or in the everywhere now also in the cities India and other places also you'll see many pashus or the animals will be standing there like vrishabha, gauhu, shunakaha. They all will be roaming around the mostly the vrishabha they are like which are not
which are not looked after by Gopalaha. Gopalaha, Palitaha santi tatraiva. So they will be standing there doing something or eating something. Iva Romanthayamanaha. Romantha. What is Romanthanam? Romanthanam is a very interesting word. Romanthaya. Romanthaya त्यजतु. Romanthanam. Romanthayamana इति अस्ति. Romanthanam is manthanam. Yatha Romanthanam. Romanthanam is like yatha pashuhu अथवा गौः सर्वदा खादति किल चर्वणं करोति. Regurgitation. Dictionary says ruminating. Ruminating. So regurgitation, rumination. Okay. Ruminating. ಅದು ಕನ್ನಡ ಮೆಲ್ಲತ್ತಿರ್ತದೆ ಯಾವಾಗಲೂ. रोमन्थायमानः तिष्ठामि. अहं किं कुर्वन् तत्र तिष्ठामि रोमन्थायमानः इत्युक्ते सर्वदा किमपि खादनं कुर्वन् तत्र तिष्ठामि. किमपि खादनं सर्वदा पशवः किं कुर्वन्ति सर्वदा तेषां हास्यं वदनं तस्य मुखे किमपि भवति एव सर्वदा तत्र किमपि चर्वणं भवति. If you say any cow or something, they will be always eating something. They will be always moving. Something will be in their mouth. रोमन्थायमानः तिष्ठामि. सः इदानीम् अहं तस्य दरिद्रतया तस्य इत्युक्ते कस्य चारुदत्तस्य दरिद्रतया यत्र तत्र चरित्वा यत्र तत्र इत्युक्ते here and there इतस्ततः चरित्वा गृहपारावतः इव. What is पारावत? पारावत is पारिवाಳ. कपोतः. पिजियान्. कपोत गृहपारावतः गृहे यः पालितः कपोतः अस्ति तथा अरण्ये स्वतन्त्रः नास्ति. गृहे पालितः पारावतः कपोतः यथा चरित्वा इव आवासनिमित्तम् अत्र आगच्छामि. आवासनिमित्तम् इत्युक्ते केवलं वासार्थं केवलं निवासार्थं केवलं तत्र रात्रौ इतस्ततः दिनकाले अथवा दिनसमये इतस्ततः चरति बहिः चरति पारावतः पुनः रात्रि अथवा सायं समये पुनः आगच्छति गृहं. किमर्थं शयनार्थं पुनः आगच्छति. ओके इति हा अवस्थे इति अत्र तुलयसि. यु आर् टेस्टिंग मी व्हाट यः नाम अहं. So overall I think you got the idea because of the meaning of the words. No, तत्र भवतः चारुदत्तस्य तस्य इति पुनः तत्र अन्वयः. तत्र भवतः चारुदत्तस्य समृद्ध्या अहोरात्रं प्रयत्नसिद्धैः उद्गारसुरभिगन्धिभिः मोदकैः एव अशितः. मोदकैः प्रयत्नसिद्धैः उद्गारसुरभिगन्धिभिः मोदकैः इत्युक्ते मोदकानि खादित्वा. How are the modakas? How are those laddus? Sweets? Surabhigandhibhi modakaihi. They are very good smelling.
nice smelling, that kind of modakas, after eating that, prayatna siddhe udgara surabhihi, means after eating them, what happens? Udgara comes. What is udgara? Uccha shabda means santoshena संतोषम आनंदम अभवत् संतोषम अभवत् संतोषम भवति अथवा like after eating a lot you have that burp. So having those kind of, I was ashitah, I had eaten them, means I was bhuktah, I used to eat them. Abhyantara chatushalaka dware upavishtaha. So I used to sit in that central place in the house when Charudatta was having the samruddhi. And ahoratra, day and night I was eating and sitting there. Upavishtaha malka shata parivrutta chitrakaraiva angulibhi spruštva apanayami. So that what? As if Chitrakara, as like a painter is surrounded by hundreds of those paint vessels, small vessels, like what Angulik, the Chitrakara does, he takes small paint from something and then pushes it away, right? Or he actually sahapi sprushati sarvam. Kinchit sprushati. Painting means he touches this one, this paint first, that paint first, this paint first, again, like that. When there was a samruddhi in the Charudattasya grihe, so he was Maitreya was also eating a lot, surrounded by a lot of these, like the Chitrakara was surrounded by those paint vessels, he was also surrounded by a lot of those eatables, food vessels around him. And he was also tasting each of them. Spruštva, kinchit, sprušatisma. Each one of them. So he was continuously eating each of them. And Nagara Chattura Rishabhaiva, as if like a Nagara Chattura in the city, in the crossroad, how the Rishabha is standing there always eating, ruminating something. Ana tishtami ityukte tishtami smai iti. Tishtami is like I used to iti chintaniyam. Tishtami means not now, because ruddhi samapta asti. Idanim ruddhi nasti, daridhrata asti iti. Tishtami ityukte tishtami sma purvamasit yada ruddhi tada tishtami sma sa idanim ham, that me, that who was doing this, that me, soham idanim tasya daridrataya charudattasya daridrataya nirdhanataya yatra tatra charitva. So he is now daridrata asti gruhe kimapi yatra khaditamapi nasti kimapi. So there is nothing to eat. So idanim yatra tatra itastata charitva. Because to eat I have to go here and there to seek the food. Graha paravataya. But avasa nimittam atra agacchami. Punah भोजनं कृत्वा कुत्रचित् आवासनिमित्तं पुनः सायं वासनिमित्तं तथा तत्र शयननिमित्तं गृहपारावत यथा पारावत कपोत as the pigeon comes back again, he also comes every evening after eating here and there to again just to sleep there in the house. So Mahoday, abhyantara ityukte kim? Abhyantara? Abhyantara madhye chatushalakadware, abhyantara chatushalakadware, where the four shalas meet, in that place, in the middle. Abhyantara means inside, in the middle. I used to sit there eating all this when it was having a good time. उत्तम. Next one. एष च आर्य चारुदत्तस्य प्रियवयस्येन
चूर्णवृद्धेन जाति कुसुमवासितः प्रावारकोऽनुप्रेषितः सिद्धिकृतदेवकार्यस्य आर्यचारुदत्तस्य उपनेतव्य इति। सो एष च आर्यचारुदत्तस्य प्रियवयस्येन चूर्णवृद्धेन जातिकुसुमवासितः एकः शब्दः अहं चिन्तयामि। प्रावारकः अनुप्रेषितः सिद्धिकृतदेवकार्यस्य आर्यचारुदत्तस्य उपनेतव्य इति। So let's break this. Just here we'll break one. Okay. एषः इत्युक्ते प्रथमा विभक्ति अस्ति। अन्यत्र कुत्र प्रथमा विभक्ति अत्र दृश्यते? So from जातिकुसुमवासितः प्रयोगे प्रावारकोऽनुप्रेषितः। So just from here to here we'll break this. एषः जातिकुसुमवासितः प्रावारकः अनुप्रेषितः इति प्रथमाविभक्ति अन्वयः अस्ति। तदा जाति इति त्यजतु, अनन्तरं पश्यामः। कुसुमवासितः प्रावारकः अनुप्रेषितः, एषः प्रावारकः अनुप्रेषितः। प्रावारक इति पूर्वं दृष्टमस्ति। किमर्थं प्रावारक अस्य अर्थः कः? अगेन् कम्बल, शाल् इति आच्छादनम्। एषः प्रावारकः, एषः आच्छादनम्, इदम् आच्छादनम् अनुप्रेषितः। अनुप्रेषित इत्युक्ते प्रेषित एव। केन प्रेषितः? चूर्णवृद्धेन। चूर्णवृद्धेन। पुनः चूर्णवृद्धेन इति तृतीया विभक्ति कुत्र अस्ति? अत्र प्रियवयस्येन। प्रियवयस्येन चूर्णवृद्धेन। कस्य वयस्यः सः? कस्य प्रियवयस्यः? वयस्य इत्युक्ते मित्रं। चारुदत्तस्य मित्रं। चारुदत्तः कीदृशः अस्ति? आर्यः। आर्यचारुदत्तस्य प्रियवयस्येन प्रियमित्रेण चूर्णवृद्धेन प्रावारिकः अनुप्रेषितः एषः। पुनः प्रावारकः कीदृशः अस्ति? कुसुमवासितः अस्ति। कुसुमवासितः इत्युक्ते, कुसुमम् इत्युक्ते जानीमः, कुसुमं पुष्पं। वासितः, वासितः इत्युक्ते सुगन्धयुक्तः। सुगन्धयुक्तः। पुष्प इव सुगन्धितः अथवा पुष्पगन्धितः। एतत् जातीकुसुम इति, जाति इति कुसुमविशेषं। कुसुमविशेषः यथा एकः विशिष्टं कुसुमं पुष्पम् अस्ति। one kind of kusuma, jati kusuma, something like mogra or something. Jati kusuma आसीत् तेन सुगन्धितः प्रावारक अनुप्रेषितः. So by चूर्णवृद्धः sent. चूर्णवृद्धः पूर्वमपि दृष्टं. हु वा चूर्णवृद्धः? पूर्वं कुत्र आगतं चूर्णवृद्धः? तत्र निन्दितवान् खलु सः सूत्रधारः पत्नीं। तदा कः, केन उक्तम् एतत् उपवासं करोतु इति? तत्र भवतः मित्रेण चूर्णवृद्धेन इति उक्तम्। चूर्णवृद्ध एव भवान् उपवासं करोति इति चूर्णवृद्ध एव भवती उपवासं करोति चूर्णवृद्धेन एव उक्तम्। तत्र चूर्णवृद्धः, इदानीं चूर्णवृद्धः अस्तु प्रियः चारुदत्तस्य मित्रम्। अग्रे सिद्धीकृतदेवकार्य अनुप्रेषितः सिद्धीकृतदेवकार्यस्य
आर्यचारुदत्तस्य उपनेतव्यः इति। उपनेतव्यः इति पुनः प्रावारक इति तस्य विशेषणं। प्रावारकः अनुप्रेषितः, उपनेतव्यः प्रावारक उपनेतव्यः। उपनेतव्य इत्युक्ते समीपं नेतव्यम्, उपनेतव्य, समीपे समीपे नेतव्य। कस्य समीपे? चारुदत्तस्य। चारुदत्तस्य समीपे नेतव्यः प्रावारकः। कीदृश चारुदत्तः? सिद्धीकृतदेवकार्यस्य। देवकार्य यथा बहुव्रीहि अस्ति, देवकार्यं कृतवान् अस्ति। देवकार्य सिद्धीकृत इत्युक्ते समाप्तवान्, पूरितवान्। सिद्धि इत्युक्ते पूर्णम् अभवत्। तस्य पूर्णम् अभवत्, समाप्तम् अभवत्। वाट् डिड् ही फिनिश्? कंप्लीटेड देवकार्यं। यः चारुदत्तः देवकार्यं समाप्तवान् अस्ति, तस्य चारुदत्तस्य समीपे एषः प्रावारकः उपनेतव्यः इति। चारुदत्त who has completed the devakarya, to that Charudatta take this the pravaraka or the kambala. So what is devakarya? Is a no, Charudatta is not upavasa. Devakarya like is a regular worship. Oh. Charudatta is like a everyday what is nitya karma bhavati. अनुष्ठान प्रार्थना इति। ओके। अनुष्ठानं भवति, यदा प्रातः देवपूजनं भवति तदा। So completed, once one he has completed, then to take him to take this kambala or shawl to him. Tadyavad arya charudattam pashami. So that kambala is with this Maitreya now, and now I have to take it to this Charudatta, and it is given by this Chunavruddha. Tadyavad. So for now, arya charudattam pashami. I am going to see this Charudatta. Pashami iti asti that mudrana dosha. Pashami arya charudattam pashami. Where is arya charudatta? I am going to see him because I have to hand over this kambala to him. So parikramya avalokya cha, again he on the stage he turns around and looks around, and then parikramya avalokya cha esha arya charudattah. So this is arya charudatta. Now charudattasya pravesha bhavati tatra. Idanim siddhikruta devakaryah arya charudattah. Siddhikruta devakaryam samaptavan asti. He has completed the pujana karya, devakarya, and then grahadevatanam balim haran itah eva agacchati. Grahadevatanam balim haran ita eva agacchati. Itah eva agacchati. Saha siddhikrita devakarya deva pujanam samapanam krutva itah eva agacchati. Itah ityukte atra eva agacchati. Katham agacchati? किं कुर्वन् आगच्छति? गृहदेवतानां बलिं हरन्, बलिहरणं कुर्वन् इत एव आगच्छति. अत्र गृहदेवताः सन्ति, तासां बलिहरणं कुर्वन्. व्हाट इज बलिहरणं? नैवेद्यं. So this is offering, like some food they have to offer. This has to be done every day technically. Like siddhikrita offer devakarya deva pujanam samapya every day deva puja anantaram yatha bhutabali pitrubali devabali ita bhavati. Grahadevatanam balim haran. Grahadevataः bhavanti,
So this is like a conceptual, like graha devata atra bhavanti, devata bhavanti, graha bhavati. So we'll have to offer some food, like a sacrifice, like a bali, some token. Graha devata. So one is devata, one is pitru bali, other is bhuta bali. Bhuta bali, like you have to keep some food outside. As a bhuta. Bhuta means all the animals outside, like birds or ants or deer outside, even the dogs. They are also part of this our own world. We are not the only occupants here of this planet. So everybody has to eat something. So this is that after pujanam krutva, we have to give them also something. Devata who give us this rushti, etc. So to them also we have to offer something. Pitru, Devata, to them also we have to offer something. So now, after completing the pujanam, so he is coming here, Prahade Devata Balim, so giving, he is going to give the bali now, that offering, and for that purpose, he is coming my side, towards me. With that, we'll stop here. Okay. Astu. धन्यवादः महोदय. धन्यवादः महोदय. Thank you. शुभरात्रि. रात्रि शुभदिनम्. Shubhanam.